इदानीं किं किं दृष्टवन्तः स्यूते पुस्तकमस्ति स्यूते लेखनी अस्ति लेखनी कुत्र अस्ति स्थालिका अस्ति स्थालिकायां कुङ्कुमम् अस्ति सर्वदा अन्नमन्न छात्रा क्रीडन्ति प्रश्नवाक्यं जलं कुत्र अस्ति उत्तरं द्रोण्यां जलं भवति अथवा कूप्यां जलं भवति अथवा चषकः भवति चषके जलं भवति चषके जलमस्ति गठे जलमस्ति कूप्यां जलमस्ति नद्यां जलमस्ति जलं कुत्र अस्ति जलं नद्याम् अस्ति मन्दिरं मन्दिरे भक्ताः नमन्ति मन्दिरे पूजा भवति पूजा कुत्र भवति अनन्तरं बालकः उत्तिष्ठति अथवा माता इदानीं बालकः माता उत्तिष्ठति माता कदा उत्तिष्ठति चतुर्वादने पुत्रः उत्तिष्ठति तद् पूर्वं सर्वं कथयति महदा पञ्चवादने माता पञ्चवादने प्रश्नवाक्यं मन्दिरे पूजा भवति विशेषपूजा मन्दिरे कदा विशेषपूजा मन्दिरे आरतिं भवति कदा कुत्र कुत्र मन्दिरं कुत्र अस्ति मन्दिरं पोन्नम्बलं सारी मध्ये अस्ति अय्यप्प मन्दिरं नगरे अस्ति कुत्र अस्ति कदा मन्दिरं समीपे अस्ति अस्ति कुत्र अस्ति अनन्तरं कदा कदा पठति कदा लिखति पिता कदा भ्रमणं करोति पिता प्रातःकाले भ्रमणं करोति कदा कुत्र कति कति जनाः सन्ति एकवारं गणनां कुर्मः वा एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश एकादश द्वादश त्रयोदश चतुर्दश पञ्चदश षोडश सप्तदश अष्टादश नवदश विंशतिः एकं द्वे द्वादश त्रयोविंशतिः चतुर्विंशतिः पञ्चविंशतिः षड्विंशतिः सप्तविंशतिः अष्टाविंशतिः नवविंशतिः त्रिंशत् त्रिंशत् जनाः अत्र प्रकोष्ठे सन्ति कति जनाः सन्ति प्रकोष्ठे जनाः सन्ति अन्ये किमपि पृच्छतु मां पृच्छतु अथवा भवन्तः वदन्तु द्वयमपि श्रुतं मां किमपि पृच्छतु एकवाक्यं भवान् कदा पठति अथवा भवान् कदा उत्तिष्ठति पृच्छतु नो चेत् भवन्तः एव वदन्तु कति छात्राः विद्या अहम् उत्तरं न ददामि भवतु प्रश्नमेव पृच्छतु उत्तममेव अत्र किमपि एकवाक्यं वदतु अथवा प्रश्नं पृच्छतु कदा कुत्र अस्ति कृष्णचित्रं कुत्र अस्ति कृष्णचित्रं प्रकोष्ठे अस्ति अध्यापकः कुत्र अस्ति शीघ्रं शीघ्रं स्वीकरोतु अध्यापिका कुत्र अस्ति उत्तमं भवतः गृहं कुत्र अस्ति उत्तमं
भवान कुत्र भ्रमणं करोति भवान कुत्र भ्रमणं करोति उत्तमं अहम् उत्तमं नाम उत्तरं न ददामि प्रश्नमेव भवतः पृच्छतु मन्दिरं कुत्र अस्ति भारतमातुचित्रं कुत्र अस्ति तदेव सर्वे मुखम् उद्घाटयन्तु भवान् एकवाक्यं वदतु किमपि पृच्छतु किमपि एकवाक्यं वदतु अथवा अहं संस्कृतं वदामि इति वदतु मुख उद्घाटनेन भाषणं भवति किल मौनेन अत्र न विद्यालयेषु अध्यापकः वदति मौनम् उपविशतु इति वदति वा न वदति वा परस्परं भाषणं मौनम् अत्र वदतु वदतु इति वदति संस्कृतस्य वैशिष्ट्यम् अत्र छात्राः वदन्तु वदन्तु इति शिक्षा वदति तत्र विद्यालयेषु न वदतु न वदतु इति अध्यापकः वदति अतः न वदतु इति कारणात् किमपि मुखात् न आगच्छति अत्र भवन्तः वदन्तु उत्तमं रेल्स्थानकं कुत्र अस्ति उत्तमम्